हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 15. दिनम्। अधुना वयं द्वितीय अध्यायं प्रति गच्छामः। तत्र वस्तुतः व्यासेन यदा लिखितं तदानीम् अध्यायशः एव तत्र विभागः कृतः वर्तते। परन्तु तत्र अध्यायनामानि तु अग्रे आगतैः आचार्यैः प्रदत्तानि इति अस्माभिः ज्ञेयम्। अस्तु, अत्र द्वितीयाध्यायस्य आरम्भात् प्राक् अस्माभिः एकवारं स्थूलपरिचयः प्राप्तव्यः वर्तते। अत्र एकवारं द्वितीयाध्यायस्य परिचयं प्राप्य वयम् अग्रे सरामः। तत्र वस्तुतः विषयद्वयम् अत्र द्वितीयाध्यायस्य वर्तते। एकः विषयः सम्पूर्णभगवद्गीतायाः विषयः तु आत्मज्ञानम् अथवा ज्ञानम् इत्येव तत्र विषयः वर्तते। तस्य आरम्भः अत्र द्वितीयाध्याये भवति इति विशेषः। द्वितीयः विषयः तत्र सम्पूर्णभगवद्गीतायाः सारः अस्मिन् अध्याये अस्ति इत्यपि अत्र विशेषः। यदि एतम् अध्यायं वयं सम्यक् पठामः तर्हि सम्पूर्णभगवद्गीतायाः सारः अस्माभिः अवगम्यते। ततः परं तत्र सूक्ष्मविषय अवगमनार्थं तत्र पृथक् पृथक् अग्रिम अध्यायान् वयं पठितुं शक्नुमः, परन्तु अत्र सारः अस्माभिः प्राप्यते। तथा द्वितीयाध्याये अपि सारः भवति। पुनः अन्तिमाध्यायः 18 अध्यायः यः अस्ति तत्रापि सारः एव भवति। अतः अत्र अस्य अध्यायस्य अपरं नामापि अस्ति उपक्रमाध्यायः इत्यपि उच्यते। यतः अत्रैव वस्तुतः गीताशास्त्रविषय आरम्भः अत्र भवति इति कारणेन अत्र अयम् अध्यायः उपक्रमाध्यायः इत्यपि उच्यते। अत्र अध्यायस्य एकवारं स्वरूपम् एकवारं पश्यामः। अत्र द्वितीयाध्यायस्य यथा वयं प्रथमाध्यायं भागद्वयं वयं कृतवन्तः, प्रथमभागः द्वितीयभागः इति। प्रथमभागे युद्धक्षेत्रवर्णनं, द्वितीयभागे अर्जुनस्य विषादः इति। तथा अत्र अपि द्वितीयाध्याये अपि 4 भागाः भवन्ति। 4 भागेषु सम्पूर्णगीताशास्त्रस्य सारः तत्र भवति। क्रमशः एकवारं तद् वयं पश्यामः तान् विभागान्। अत्र आरम्भे तत्र 10 श्लोकाः भवन्ति। प्रायशः 9 श्लोकाः वा 10 श्लोकाः वा भवन्ति। तत्र परिचयः भवति। अत्र वस्तुतः प्रथम अध्याये यः विषयः तत्र उक्तः आसीत् अर्जुनेन, अथवा यद् अनुभूयमानमासीत् अर्जुनेन तदेव अत्रापि भवति, परन्तु अत्र विषयः भिन्नः भवति। अत्रापि सः एव विषयः, सः विषादमेव अनुभवति अत्रापि, परन्तु अत्र 10 श्लोकेषु अस्माभिः किं ज्ञायते, अत्र वेदान्तशास्त्रस्य लघुपरिचयं प्राप्तुं वयं शक्नुमः। इत्युक्ते परिचयः नास्ति, परन्तु वेदान्तशास्त्रविषयः अपि कश्चन अस्ति इति अत्र विशेषः। अतः प्रथमभागः पृथक् भवति। तत्र वेदान्तविषयः नास्ति, अत्र आत्मविषयः वा वेदान्तविषयः वा नास्ति, परन्तु अत्र लघुपरिचयः एव भासते तत्र। अतः सः पृथक् भागः भवति। 9 श्लोकाः अथवा 10 श्लोकः अपि भवितुमर्हति। वस्तुतः 10 श्लोकः अग्रिमभागस्य भवति। अस्तु, इदानीं द्वितीयभागं स्वीकुर्मः चेत् तत्र ज्ञानयोगः इति भागः। तत्र प्रायशः 20 श्लोकाः भवन्ति, इत्युक्ते उपविंशतिः श्लोकाः भवन्ति। तत्र वस्तुतः प्रधानविषयः ज्ञानम् इति तत्र प्रधानविषयः भवति। ज्ञानं नाम वस्तुतः आत्मज्ञानं वा ब्रह्मज्ञानम् इति यद्वत् अस्माभिः उच्यते। अत्र पुनः सम्प्रदायानुगुणं तत्र ज्ञानस्य अपि विवरणं भिन्नं भिन्नं दृश्यते, परन्तु अत्र ज्ञानयोगः इति द्वितीयः भागः। अत्र वस्तुतः साक्षात् यदि वयं श्लोकान् पठामः तत्र आत्मज्ञानविषयः तत्र भवति। प्रायशः तत्र पुनः 20 श्लोकाः यावन्तः श्लोकाः तत्र भवन्ति। अग्रिमतृतीयः भागः भवति कर्मयोगः इति। तत्र पुनः 20 श्लोकाः यावन्तः तत्र भवन्ति।
तत्र कर्मयोगिनां कार्याणि तथा कर्मयोगी कथं कर्म कुर्यात् अथवा कर्मयोगस्य विषयाः तत्र भवन्ति इति विशेषः। वस्तुतः जीवने अस्माभिः अनुश्रीयमाणक्रमः तु आदौ कर्मयोगः ततः परं ज्ञानयोगः इति क्रमः विद्यते। परन्तु अत्र अस्मिन् अध्याये किञ्चित् विपरीतं दृश्यते। तद् किमर्थम् इत्यपि अग्रे वयं चिन्तयामः। अत्र आदौ ज्ञानयोगः ततः परं कर्मयोगः इति क्रमः अत्र दृश्यते। पुनः तत्र चतुर्थः भागः भवति योगीलक्षणम् इति। यः योगी भवति अत्र योगिनः किञ्चित् लक्षणं भवति। एतादृशं भवति चेत् सः योगी इति किञ्चित् लक्षणं भवति। पुनः तत्र योगिनां लक्षणं वयं तत्र पश्यामः। एवं तत्र चतुर्धा अत्र भवति विषयाः। अत्र चत्वारः भागाः अत्र क्रमशः वयं पठामः। वस्तुतः अस्मिन्नेव अध्याये अधिकाः श्लोकाः भवन्ति। 270 श्लोकाः भवन्ति। तथा अन्तिम अध्याये अपि श्लोकाः अधिकाः भवन्ति। यतः सम्पूर्णगीतायाः सारः इति कारणेन तत्र अधिकश्लोकाः भवन्ति। सर्वे विषयाः अत्र स्पष्टाः भवन्ति। पुनः तत्र विस्तरेण वयं पठितुम् इच्छामश्चेत् वयं पृथक् पृथक् वयम् अग्रे पठितुं शक्नुमः। सायम् एकः विषयः। पुनः द्वितीयः विषयः अत्र साङ्ख्ययोगः इति द्वितीयाध्यायस्य नाम। अत्र अर्जुनविषादयोगः इत्यनेन तस्मिन् अध्याये अर्जुनस्य विषादः मुख्यं वर्तते अथवा तस्य प्राधान्यं वर्तते इति कारणेन तस्य अध्यायस्य नाम अर्जुनविषादयोगः। तथा अत्र अस्य अध्यायस्य नाम साङ्ख्ययोगः इति उच्यते। यत्र यत्र अध्यायनामसु योगः इति शब्दः श्रूयते तत्र सर्वत्रापि योगशब्दस्य अर्थः विषयः अथवा अध्यायः इत्येव तत्र अर्थः। अत्र योगशब्देन युज् धातोः एव तद् योगशब्दः, परन्तु तत्र योगार्थे योजनार्थे स योगः शब्दः अत्र न प्रयुक्तः। अत्र विषयः अथवा अध्यायः इति अर्थः। पुनः तत्र साङ्ख्ययोगः इति अस्य अध्यायस्य नाम। अत्र साङ्ख्यशब्दं वयम् एकवारं पश्यामः। सम्यक् ख्यायते अनेन अथवा सम्यक् ज्ञायते अनेन इति साङ्ख्यम् इति तस्य विवरणं दृश्यते। इत्युक्ते अनेन सम्यक् ज्ञायते इत्येव तत्र अर्थः वस्तुतः। अत्र पुनः सम्यक् किं ज्ञायते इति पृच्छामश्चेत् अत्र वस्तुतः अस्मिन् शास्त्रे तत् यत् अथवा किम् एतादृशशब्दानाम् अर्थः तु ब्रह्म आत्मा इत्येवम् अर्थः भवति। अतः अत्र साङ्ख्यशब्देन सम्यक् ज्ञायते इति साङ्ख्यं। पुनः सम्यक् ज्ञायते अनेन इति साङ्ख्यं। पुनः अनेन सम्यक् किं ज्ञायते इति पृच्छामः चेत् किं शब्देन ब्रह्म आत्मा इत्येवं तत्र अर्थः भवति। अतः अत्र किं ज्ञायते साङ्ख्ययोगः इत्यस्य अर्थः साङ्ख्यविषयः अस्मिन् अध्याये वर्तते इति अर्थः। अत्र साङ्ख्यशब्दस्य अर्थः अनेन एतत् सम्यक् ज्ञायते इति अर्थः। अत्र एतद् इत्यनेन अत्र ब्रह्म अथवा आत्मा इति अर्थः। संक्षेपेण वयं वदामश्चेत् अत्र आत्मज्ञानविषयः अत्र वर्तते इति तत्र अध्यायस्य नाम। अतः अत्र पश्यामः चेत् चतुर्षु भागेषु ज्ञानयोगः इति कश्चन भागः अत्र वर्तते। स एव भागः अत्र मुख्यः भागः वर्तते इति कारणेन अत्र तेन भागेन आत्मज्ञानम् अथवा ब्रह्मज्ञानं भवति इति कारणेन अस्य अध्यायस्य नाम भवति साङ्ख्ययोगः। परन्तु अत्र इतर विषयाः अपि भवन्ति, परन्तु अत्र मुख्यः विषयः ज्ञातव्यः अस्माभिः ग्रहीतव्यः विषयः तु अत्र ज्ञानयोगः इति अत्र विषयः। That's all for today. Thank you all for watching this video online. If you have any comments or feedback, you can post them in the comment section below. So there is a specific feedback form for this course. I strongly recommend you fill up that feedback form so I can get right feedback. You can also suggest any change needed in the feedback
and thank you all for watching this video online. Let us meet in the next session. Dhanyavadaha.